ॐ भास्कराय नमः। श्रीसूर्यकवचं याज्ञवल्क्य उवाच। शृणुश्च मुनिशार्दूल शूरस्य कवचं शुभं। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं। देदीप्यमानमुकुटं स्फुरत्मकरकुण्डलं। ध्यात्वा सहस्रकिरणं स्तोत्रमेधिदुदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितदुद्दितः। नेत्रे दिन्मणिः पातु श्रवणे वास्वरेश्वरः। घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कंठं मे सुरवंदितः। स्कंधौ प्रभाकरः पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वांगं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके। ददाति यः करे तस्य वशगाः सर्वसिद्धयः। सुशास्त्रो ये जपेत सम्यगोधीते स्वस्थमानसः। स्वरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विदन्ति। याज्ञवल्क्य उवाच। शृणुश्च मुनिशार्दूल शूरस्य कवचं शुभं। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं। देदीप्यमानमुकुटं स्फुरत्मकरकुण्डलं। ध्यात्वा सहस्रकिरणं स्तोत्रमेधिदुदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितदुद्दितः। नेत्रे दिन्मणिः पातु श्रवणे वास्वरेश्वरः। घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कंठं मे सुरवंदितः। स्कंधौ प्रभाकरः पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वांगं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके। ददाति यः करे तस्य वशगाः सर्वसिद्धयः। सुशास्त्रो ये जपेत सम्यगोधीते स्वस्थमानसः। स्वरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विदन्ति। याज्ञवल्क्य उवाच। शृणुश्च मुनिशार्दूल शूरस्य कवचं शुभं। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं। देदीप्यमानमुकुटं स्फुरत्मकरकुण्डलं। ध्यात्वा सहस्रकिरणं स्तोत्रमेधिदुदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितदुद्दितः। नेत्रे दिन्मणिः पातु श्रवणे वास्वरेश्वरः। घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कंठं मे सुरवंदितः। स्कंधौ प्रभाकरः पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वांगं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके। ददाति यः करे तस्य वशगाः सर्वसिद्धयः।
सुशास्त्रो ये जपेत सम्यगोधीते स्वस्थमानसः स्वरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विदन्ति। यज्ञवल्क्य उवाच शृणुश्च मुनिशार्दूल शूरस्य कवचं शुभं शरीरारोग्ययदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरत्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेदिदुदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितदुद्दितः नेत्रे दिन्मणिः पातु श्रवणे वास्वरेश्वरः घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कंठं मे सुरवंदितः स्कंधौ प्रभाकरः पातु वच्चः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वांगं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके ददाति यः करे तस्य वशगाः सर्वसिद्धयः। सुशास्त्रो ये जपेत सम्यगोधीते स्वस्थमानसः स्वरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विदन्ति। यज्ञवल्क्य उवाच शृणुश्च मुनिशार्दूल शूरस्य कवचं शुभं शरीरारोग्ययदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरत्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेदिदुदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितदुद्दितः नेत्रे दिन्मणिः पातु श्रवणे वास्वरेश्वरः घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कंठं मे सुरवंदितः स्कंधौ प्रभाकरः पातु वच्चः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वांगं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके ददाति यः करे तस्य वशगाः सर्वसिद्धयः। सुशास्त्रो ये जपेत सम्यगोधीते स्वस्थमानसः स्वरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विदन्ति। यज्ञवल्क्य उवाच शृणुश्च मुनिशार्दूल शूरस्य कवचं शुभं शरीरारोग्ययदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरत्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेदिदुदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितदुद्दितः नेत्रे दिन्मणिः पातु श्रवणे वास्वरेश्वरः घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कंठं मे सुरवंदितः स्कंधौ प्रभाकरः पातु वच्चः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वांगं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके
ददाति यः करे तस्य वशगाः सर्वसिद्धयः सुशास्त्रो ये जपेत सम्यगोधीते स्वस्थमानसः स्वरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विदन्ति। यज्ञवल्क्य उवाच शृणुश्च मुनिशार्दूल शूरस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरत्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेदिदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे मितदुद्दितः नेत्रे दिन्मणिः पातु श्रवणे वास्वरेश्वरः घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कंठं मे सुरवंदितः स्कंधौ प्रभाकरः पातु वच्चः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वांगं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके ददाति यः करे तस्य वशगाः सर्वसिद्धयः सुशास्त्रो ये जपेत सम्यगोधीते स्वस्थमानसः स्वरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विदन्ति। इति श्रीमद्याज्ञवल्क्य मुनिर्विरचितं सूर्यकवचं सम्पूर्णम्। इति श्रीमद्याज्ञवल्क्य मुनिर्विरचितं सूर्यकवचं सम्पूर्णम्।